विघ्ननाशिन्यै नमः नाशिन्यै नमः विघ्ननाशिन्यै नमः विघ्ननाशिन्यै नमः तेजोवत्यै नमः वत्यै नमः तेजोवत्यै नमः तेजोवत्यै नमः त्रिनयनायै नमः त्रिनयनायै नमः लोलाक्षि कामरूपिण्यै नमः कामरूपिण्यै नमः लोलाक्षि कामरूपिण्यै नमः लोलाक्षि कामरूपिण्यै नमः मालिन्यै नमः मालिन्यै नमः हंसिन्यै नमः हंसिन्यै नमः मात्रे नमः मात्रे नमः मलयाचलवासिन्यै नमः वासिन्यै नमः मलयाचलवासिन्यै नमः मलयाचलवासिन्यै नमः सुमुख्यै नमः सुमुख्यै नमः नलिन्यै नमः नलिन्यै नमः